पितृपक्षात् अवश्य श्रवणपठन करावे पितृस्तुतिस्तोत्र हर्चितानां मूर्तानां पितॄणां दीप्त तेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषां इन्द्रादीनां च नेतारो दक्षमारे चयोस्तथा सप्तर्षिणां तथा ता न्येषां तान् नमस्यामि कामदान् मन्मदीनां मुनीन्द्राणां सूर्यचन्द्रामसुस्तथा तन् नमस्याम्यहं सर्वां पितृ न नक्षत्राणां ग्रहाणां च देवापृथिवस्तथा नमस्यामि कृताञ्जलिः ते वर्षिणां जनेतृश्च सर्वलोका नमस्कृतां अक्षयस्य सदा तातॄन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः वे वर्षिणां जनेतृश्च सर्वलोकनमस्कृतान् अक्षयस्य सोमाय सदा धातॄन् नमस्येऽहं कृताञ्जलिः प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयं भुवे नमस्यामि ब्रह्मणे योगचक्षुषे स्वसाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमम् पीतर जगता अग्निरोथ्वाण् नमस्यामे पितृनह अग्निशोचम विश्व यत एक दशेष ते तो तेजसी ये चैते सोम जगत्स्वरूपिणीश्चैव तथा ब्रह्मस्वरूपिणा तेभ्यो अखिलेभ्यो यो योगिभ्यः पितृभ्य यतमानसः नमो नमो नमस्ते मे प्रसीदन्तु स्वदा भुजा